नासानिगं हृदय गिरणा पशुपते भवाञ्जघ्ना सर्वामान्तन्वाभ्यामी सान्नामन्यो न महादेवन्तः पार्श्वे नो ग्रन्थेन वनुष्टु किशिङ्कोशाभ्याम् उग्रान् लोहितेन मृतृगुं सौवर्त्येन वडो मृडिगे मरुतो बलेन साध्यां प्रमुदा भवस्य कण्ठगं रुदस्यन्तः पार्श्वे नो महादेवस्य कृच्छिवस्य वानिष्ठुः पशुपतिः पुरीताता हरिः ओम ऊर्ध्वा स्वाहा वाजस्य मे प्रसवस्य मे प्रसिद्धिश्च मे धीतिश्च मे कृतुश्च मे स्वस्य मे श्लोकश्च मे स्वस्य मे श्रुतिश्च मे ज्योतिश्च मे जजनेन कल्पान्तां प्राणश्च मे बाणश्च मे व्यानश्च मे सुश्च मे चित्तांच मे आदितांच मे वाक्च मे चक्षुश्च मे श्रोत्रांच मे दशश्च मे बलांच मे यजनेन कल्पान्तां ओजश्च मे सहश्च मे आत्मच मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थीनि च मे परोगुंखि च मे शरीराणि च मे आयुष्च मे जरा च मे यजनेन कल्पान्तां